सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् विष्णुः कौशिकादीनां सन्तोषाय सङ्गीतमहोत्सवस्य आयोजनं कृतवान्। तदवसरे तुम्बुरु नामकः गायकः आमन्त्रितः। गानान्ते सर्वेषां पुरतः विष्णुः तुम्बुरुं सत्कृतवान्। नारदः एतत् सोढुं न शक्तवान्। सः दुःखेन शोकेन च आक्रान्तः। ब्रह्मादयः ततः गताः। तुम्बुरुः अपि तत् स्थानात् निर्गतवान्। तदापि विष्णुः नारदस्य विषये विशेषावधानं न दत्तवान्। स्मितम् अपि न अदर्शयत्। एतस्मात् नितरां खिन्नः नारदः लक्ष्मीं स्वव्यथां निवेदयितुम् इच्छन् तस्याः समीपं गतः। किन्तु दासीभिः लक्ष्म्याः समीपं गन्तुं तस्मै अवसरः न दत्तः। ततः नारदस्य क्रोधः प्रवृद्धः। सः आत्मनियन्त्रणहीनः भूत्वा लक्ष्मीं शप्तवान्। भवती राक्षसीगर्भात् पृथिव्यां जन्म प्राप्य अनिष्टस्य बालकस्य जननी भवतु इति। किञ्चिदनन्तरं तस्य क्रोधः उपशान्तः। लक्ष्मीः शप्ता यत् ततः तदीयं सङ्गीतज्ञानं विलुप्तं जातम् आसीत्। अतः नारदः पश्चात्तापम् अन्वभवत्। सः विष्णुम् उपसर्प्य प्रवृत्तं सर्वं निवेद्य कृतस्य दोषस्य परिहाराय मया किं करणीयम् इति अपृच्छत्। तदा विष्णुः उपदिष्टवान्, भवान् गानबन्धुनामकस्य दिव्योल्लुकस्य समीपं गत्वा तस्मात् गानं शिक्षेत। सः मानससरोवरस्य उत्तरदिशि स्थिते पर्वते निवसति। एतत् श्रुत्वा नारदः विस्मितः अभवत्। अनन्यगतिकः सः गानबन्धुं द्रष्टुम् अगच्छत्। गन्धर्वकिन्नरयक्षादिसमूहः गानबन्धुं परितः स्थितः आसीत्। गानबन्धुः नारदस्य आगमनं दृष्ट्वा प्रणम्य यथाविधि सत्कृत्य पूजयित्वा पृष्टवान्, अहो परमसौभाग्यं मम। नारदवर्य, कथ्यताम्, किम् आगमनप्रयोजनं? भवदर्थम् अहं किं कर्तुं शक्नुयाम्? विष्णुना आयोजिते उत्सवे यद् घटितं तत्सर्वं गानबन्धुं श्रावयित्वा नारदः, भवान् स्वशिष्यत्वेन माम् अङ्गीकृत्य सङ्गीतं शिक्षयेत् इति प्रार्थितवान्। गानबन्धुः एतं प्रस्तावं सहर्षम् अङ्गीकृतवान्। ततः नारदः गानबन्धुतः सङ्गीतं शिक्षित्वा पुनरपि गानसामर्थ्यं प्राप्तवान्।